सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन राजा सः आत्मानं नास्तिकं मन्यते स्म। कदाचित् तं द्रष्टुं कश्चन सन्यासी आगतवान्। राजानम् आशिषा अनुगृह्य सः मन्दहासपूर्वकम् अपृच्छत्, भगवतः कृपया भवतः देशे सर्वं कुशलं खलु इति। एतत् श्रुत्वा राजा असन्तोषेण अवदत्, देशे सर्वं कुशलमेव, किन्तु अत्र न भगवतः दयायाः पात्रता कापि। सर्वं मम प्रयत्नेन एव सिद्धम्। तदा सन्यासी मन्दहासं प्रकटयन् एव पुनः अपृच्छत्, किं भवान् भगवतः सत्तां न अङ्गीकरोति? राज्ञा उक्तं, सर्वथा नैव, अहमस्मि नास्तिकः। एवम् इति सकृत् उक्त्वा सन्यासी अपृच्छत्, भवदधीनाः अधिकारिणः सत्यं वदेयुः उत असत्यं? भवतः अपेक्षा का एतस्मिन् विषये? सत्यमेव वदेयुः ते, असत्यकथकं शूलम् आरोपयिष्यामि अहम्। किं भवान् मानवतायाः कल्याणमिच्छति? तदेव मम लक्ष्यं। दीनदारिद्रादीनां सेवा एव मम चरमं लक्ष्यम्। भवान् स्वदेशं विशेषसौन्दर्योपेतं द्रष्टुम् इच्छति उत कुरूपोपेतं? मम देशः परमसुन्दरः भवेत् इति मम इच्छा। एवं तर्हि स्पष्टं यत् भवान् भगवतः सत्ताम् इच्छति इति। भगवत्तत्त्वं भवति सत्यं शिवं सुन्दरं च। यत्र सत्य शिव सुन्दरताः तिष्ठेयुः तत्र भगवान् तिष्ठेत् एव। भगवतः अस्तित्वं विना सत्य शिव सुन्दरताः न सिद्ध्यन्ति, सन्यासी अवदत्। एतस्मात् प्रभावितः राजा भगवत्तत्त्वविषये सन्यासिनं बहून् प्रश्नान् अपृच्छत्। सन्यासिनः बोधनस्य कारणतः अल्पे एव काले सः भगवति श्रद्धावान् जातः।